समग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्तं सौन्दर्या प्रकरमकरन्दं विकिरति तवास्मिन् मन्दारा स्तवकसुभगे यातु चरणे निमज्जन्मज्जीवः चरणशरणः षट्चरणतां पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्थलन्तस्ते केलं भवनकलहं सा न जहति अधस्तेषां शिक्षां सुभगमणिमञ्जीररणिता चलादा चक्षाणं चरणकमलं चारुचरिते तदास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वरभृतः शिवस्वच्छाया घटितकपटा प्रच्छदपटः त्वदीयानां वासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रसैव दृशां दोग्धिकुतुकम् अराराकेशेषु प्रकृतिसरला मन्दहसिते शिरीषा वाचित्ते दृशदुबलशोभा कुचतटे वृषं तन्वी मध्ये मृदुरसिजारोह विषये जगत्त्रातुं शम्भो जयति करुणा काचिदरुणा अलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिकर्पूरै मरकतकरण्डं निबिडितम् अथ